मंगलो भूमिपुत्रष्ट ऋणहर्ता धनप्रदः स्थिरासना महाकाज सर्वकर्म विरोधकः लोहितो लोहिताचक्ष सामगानां कृपाकरः धरात्मजकुजो भूमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम् स्तोत्रमंगारकस्यैतत् पठ नित्यं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष मृणमाशो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुरारार्ध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चिशक्रविष्णूनां मनुष्यां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भजाततः एभिर्द्वादशभिश्लोकैर्यस्तोति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा इति श्रीऋणमोचक मंगलस्तोत्रं सम्पूर्णम्।